श्रीधन्वज्रपञ्जरकवचम्। नीलाम्बरो नीलवपुः किरीटीघ्रग्रस्थितास्त्रकरो धनुष्मान्। चतुर्भुजः सूर्यसुतः प्रसन्नः सदा मम स्याद्वरदः प्रशान्तः। श्रीब्रह्म उवाच। शृणुध्वं ऋषयः सर्वे शनिपीडाहरं महत् कवचं शनिराजस्य सौरैरिदमनुत्तमम्। कवचं देवतावासं वज्रपञ्जरसङ्गकम् शनिश्चरप्रीतिकरं सर्वसौभाग्यदायकम्। अथ श्रीशनिवज्रपञ्जरकवचम्। ॐ श्रीशनिश्चरः पातु भालं मे सूर्यनन्दनः। नेत्रे छायात्मजः पातु पातु कर्णं यमानुजः। नासां वैवस्वतः पातु मुखं मे भास्करः सदा। निग्धकण्ठश्च मे कण्ठं भुजौ पातु महाभुजः। कन्धौ पातु शनिश्चैव करौ पातु शुभप्रदः। वक्षः पातु यमभ्राता कुक्षिं पात्वसि तत्तथा। नाभिं गृहपतिः पातु मन्दः पातु कटिं तथा। उरुममान्तकः पातु यमोजानुयुगं तथा। पादौ मन्दगतिः पातु सर्वाङ्गं पातु पिप्पलः। अङ्गोपाङ्गानि सर्वाणि रक्षेन मे सूर्यन् फलश्रुतिः। इत्येतत् कवचं दिव्यं पठेत् सूर्यसुतस्य यः। न तस्य जायते पीडा पीतो भवति सूर्यजः। व्यजन्मद्वितीयस्थो मृत्युस्थानगतोऽपि वा कर्तृस्थो गतो वापि सुप्रीतस्थो सदाशनिः। अष्टमस्थो सूर्यसुते व्यये जन्मद्वितीयगे कवचं पठते नित्यं न पीडा जायते क्वचित्। इत्येतत् कवचं दिव्यं सौरैर्यनिर्मितं पुरा। द्वादशाष्टमजन्मस्तदोषान्नाशयति सदा। जन्मलग्नस्थितान् दोषान् सर्वान्नाशयति प्रभु। इति श्रीशनिवज्रपञ्जरकवचं सम्पूर्णम्। ॐ